इदानीं तु अत्र परिशीलनं प्रचलति। अप्रतिम। नमो नमः। सुन्दरसुरभाषा इत्यत्र भवतां सर्वेषां हार्दं स्वागतम्। अद्य मम महाविद्यालये पाककला स्पर्धा अस्ति। तर्हि वयं पश्यामः किं किं कृतवन्तः सर्वे। स्वस्य गृहतः एव व्यञ्जनं पक्त्वा आनयतु इति सूचना आसीत्। अहं रसपूरिकां पक्तवती, दधिवटकान् अपि पक्तवती। इदानीं तु अत्र परिशीलनं प्रचलति। अस्माकम् अध्यापकाः अत्र आगत्य परिशीलनं कुर्वन्ति। दर्शयामि। इदानीं ते समीपम् आगच्छन्ति। अहं भयम् अनुभवामि। इदानीं किञ्चित् भयम् अनुभवामि। अत्र मम व्यञ्जने सन्ति। व्यञ्जने स्तः पश्यामः किं भवति। या आहेत पाकातल्या पुऱ्या आणि हे दहीवडे। रसपूरिकां कथं पचामः इति अहम् अत्र कथितवती। दधिवटकान् कथं पचामः इति अत्र उक्तवती। छान झालंय ग, टेस्टी झालंय। नमो नमः। नमो नमः। भारी आहे। अद्यतनचलच्चित्रं कथमासीत् इति कमेण्ट्स् मध्ये सूचयन्तु। सम्यक् अस्ति चेत् लैक् कुर्वन्तु, सब्स्क्रैब् अपि कुर्वन्तु। धन्यवादः।